नमः। ॐ सर्वमायाभञ्जनाय नमः। ॐ रक्तोपपुंशकारकाय नमः। ॐ परविघ्नपरिहाराय नमः। ॐ परसौर्यविनाशकाय नमः। ॐ भीमशेषहाय कृते नमः। ॐ अन्यनागर्भसम्भूताय नमः। ॐ बालाद्रिपुरुषाय नमः। ॐ विभीषणप्रियकराय नमः। ॐ दशग्रीवकलान्तकाय नमः। ॐ लक्ष्मणप्राणधात्रे नमः। ॐ वज्रकाय नमः। ॐ महाविधिः नमः। ॐ चिरञ्जीविने नमः। ॐ रामभक्ताय नमः। ॐ दैत्यधारकाय नमः। ॐ अक्षहन्त्रे नमः। ॐ कमलनाभाय नमः। ॐ पञ्चवक्त्राय नमः। ॐ नक्किनीव्यञ्जनाय नमः। ॐ स्मिकाप्राणव्यञ्जनाय नमः। गन्धर्वमालसेनस्थाय नमः। लङ्काप्रमदारहाय नमः। सुग्रीवाय नमः। वीराय नमः। शूराय नमः। वाग्विमयिकापूजिताय नमः। कबलीकृतपराक्रमाय नमः। जितेन्द्रियाय नमः। कामसूत्रे रुद्रात्रे नमः। महारावणमर्दनाय नमः। स्फटिकाभाय नमः। वाग्धीशाय नमः। नवव्याकृतवन्दनाय नमः। चतुर्बाहवे नमः। दीनवन्दवे नमः। भक्तवत्सलाय नमः। नमः। పోలేదు అంటున్నాను. ఇంకా నాకు ఎవరు ఫోన్ చేయలేదు అనుకున్నాను. ప్రసన్నాత్మే నమః. రామకథాలోలాయ నమః. సీతాన్వేషభూతాయ నమః. వజ్రదంతాయ నమః. వజ్రణకాయ నమః. రుద్రవీర్యసముద్భవాయ నమః. జాంబవతీ ప్రీతిమర్దనాయ నమః. సీతా సమేత శ్రీరామపాదసేవ దురంధరాయ నమో నమః. ఆంజనేయ స్వామి దేవతాభ్యో నమో నమః. యస్యై सहस्कृतेन सहसा सहस्कृता मन्युरो मन्युरेवाशदेवो मन्युर्होता वरुणो जातवेदाः मानुषीर्याः पाहिनो मन्यो तवधा षडोषाः अवीः मन्यो तवस्तवीयान् तवधा विजय शत्रो नो अमित्रः पुत्रः दस्युः च विश्वावशून्याभरापुन्नः त्वं विधिमन्यो अभिभूतो जाश्वयं भूर्भामो अभिमादिशाः विश्वदर्शनि शहुरिशः स्मोजपुतरासुदेः अवागतो अश्वदगर्भ प्रचेतः तन्त्वा मन्यो क्रतोज्जीलाहं स्वातनो फलदेयायमेः अयन्ते अस्य उपमे हत्वात् प्रतीचीनः सपुरे विश्वरायः वज्रन्नभिमावदस्यो रतवो त्यावेः अभिप्रेदक्षणतो भवा मेधा उत्तराजिङ्गराहुरे दुहोमिते धरुणमुग्रमुपांशो प्रथमाभिभाव त्वया मन्यो सरधमानदन्तो अर्षमानाशो दुर्गामरुत्वः दिग्मेषव आयुधा संसिषानरो अग्निरोपाः अग्निरेवन्यो सहस्रसेनानिर्नः सहुरे होतये एतुरे त्वया मन्यो सरधमानदन्तो अर्षमानाशो दुरित्वः आवाहिता आन्ध्रे स्वामदेवताभ्यो नमो नमः। आग्नेय स्वामदेवताभ्यो नमो नमः। ॐ स्वाहा यो यो न प्रचोदयात्। ॐ प्राणाय स्वाहा प्राणाय स्वाहा व्यानाय स्वाहा उदानाय स्वाहा समानाय स्वाहा ब्रह्मणे स्वाहा मध्ये मध्ये ఉడకవాలి పూజ తర్వాత పూజ చేస్తాం. పెట్టి వాళ్ళు పెట్టి తీసుకో. పూజ అయినాయి అంటే అదొక్కటి కాదు. అది కాదు. ఆగ్నేయ దేవతాభ్యో నమో నమః. ఓం హిరణ్యపాత్రం ఆనంద దివ్యమంగళ నీరాజనమవధారయ నమస్కరోమి. జై పవనసుత హనుమాన్ కీ జై. ఈశాన సర్వవిద్యానాం ఈశ్వర సర్వభూతానాం బ్రహ్మాధిపతే బ్రహ్మోమి అస్తు సదాశివం రాఘాయ రాఘాయ సత్యశాఖినే నమో వయం why శ్రవణాయ కర్మహే తమే కామాన్ కామకామాయ మక్షో కామేశ్వరో why శ్రవణో ధాతుం కుబేరాయ why శ్రవణాయ మహారాధాయ నమః. ఓం తద్బ్రహ్మ ఓం తద్వాయుః ఓం తదాత్మ ఓం తత్సత్యం ఓం తత్సర్వం ఓం తత్రో నమః. అంతశ్చరభూతేషు గృహాయాం విశ్వమోపశోకం విశ్వసం వృద్ధారసం దృష్టకం.